अवानूचामवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवधोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तञ्चन्वमयः त्वमानन्दमयस्तञ्चन्वमयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वयप्रत्येति तं भूमिरापो नलो निलो भवः तं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणाधीं पूर्वमुच्चार्य वर्णाधीं तदनन्तरम् अनुस्वारः प्रदरः अर्धेन्दुरसितं धारेण रुक्थं येरदर्थमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तररूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः विचुर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं बिभ्राणं पाशनङ्कुशम् अभयं वरदं हस्तैः प्रधानं मूषकद्भयं नक्तं लम्बोदरं रक्तसुगन्धवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं दशुष्ट्यादु भगवतेः पुरुषात्परम् एवं ध्यायन्ति यो नित्यं सुयोगी योगिन अम्बरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः। प्रार्थना नमस्कारान् समर्पयामि ध्यायामि अक्षन्तलतो पूज चेयंडम्मा ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि सुवर्णसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि आकुतो नीळ्ळु तीसुकोनि 5 మాటలుగా వేయండి పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి స్నానం సమర్పయామి ఆపోషిష్ఠామయో భవః తాన భూర్జే దధాతన మహేరణమయ చక్షసే యో